हृदय कमल मध्ये राजितं निर्विकल्पं सदा सदखिल भेदातीतमेक स्वरूपं प्रकृति विकृति शून्यं नित्यमानंदमूर्तिं विमल परमहंसं रामकृष्णं भजामः विमल परमहंसं रामकृष्णं भजामः। सप्तत्रिंशः अध्यायः। अधरसेन गृहे उत्सवे दक्षिणेश्वरे च चतुरशीत्युत्तर अष्टादशशततमवर्षस्य सेप्टेम्बर् मासस्य षष्ठः दिनाङ्कः भाद्रपदकृष्णप्रथमा शनिवासरः। परमहंसः अधरसेनस्य गृहस्य द्वितीयाट्टस्थबैठक्खानायाम् उपविष्टवानस्ति। तस्य समीपे मुख्योपाध्यायसोदरौ नरेन्द्रः भवनाथः मास्टरः चुनिलालः हाजरा इत्यादि भक्ताः उपविष्टाः सन्ति। समयः अपराह्नस्य त्रिवादनम्। इदानीं नरेन्द्रः गायन्नस्ति। हे दीनशरण तव नाम सुन्दरम् तस्य श्रवणात् भवति अमृतधारा वर्षणम् तव नाम धनमेकमृत भवनम् हे अमरः भवति सः जनः यः तत्कीर्तयति। गभीर विषाद राशिः निमेषे विनश्यति यदा तव नाम सुधा श्रवणे प्रविशति। हृदयं मधुमयं तव नाम गानेन भवति हे हृदयनाथ चिदानन्दघन हे। सम्प्रति सः इदं गीतं गायन्नस्ति। नाथ मम इदं दिनमपि व्यर्थं भवति वा त्वमागच्छसि इति दिवानिशम् आशापथे प्रतीक्षायामस्मि। त्वं त्रिभुवननाथः अहं भिक्षुकः अनाथः येहि त्वं मम हृदयम् इति त्वां कथं वा वदेयम्। मम हृदयकुटीरद्वारम् उद्घाट्य स्थापितवानस्मि कृपां कृत्वा एकवारमागत्य मिलसि वा।